अदाष्टमोऽध्यायः। अदध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाण चापहस्ताम् अनिमादिभिरावृतामयूखैः अहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु शैदेष्वसुरेश्वराः तदकोपपराधीन चेदा शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः। अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिः निर्यान्तु स्वबलैर्वृताः। कोटिवीर्याणि 50 असुराणां कुलानि वै 100 कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया। कालका दौर्हृदा मौर्याः कालकेया सदासुराः युद्धाय यज्ञा निर्यान्तु आज्ञया त्वरिता मम। इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः। आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् यास्वने पूरयामास धरणी गगनान्तरम्। तदसिंहो महानादम् अतीव कृतवान् नृप घण्टास्वनेन तन्नादम् अम्बिका चोपबृंहयत्। धनुर्या सिंहघण्टानां नादा पूरितदिङ्मुखा निनादैर्भीषणैकाले जिज्ञे विस्तारितानना। तन्निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशं देवी सिंहस्तदा काले सरोषैः परिवारिताः। एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहानाम् अतिवीर्यबलान्विताः। ब्रह्मेश गुहविष्णूनां तदेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः। यस्य देवस्य यद्रूपं यदा भूषणवाहनं तद्वदेव हि तच्छक्तिः असुरान् योद्धुमाययौ। हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयादा ब्रह्मणशक्तिः ब्रह्माणी सा विधीयते। माहेश्वरी वृषारूढा त्रिशूलवरदारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा। कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययो दैत्यान् अम्बिका गुहरूपिणी। तथैव वैष्णवी शक्तिः गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्ग खड्गहस्ताभ्युपाययौ। यज्ञवाराहमधुरं रूपं या बिभ्रतो हरेः शक्तिः साप्यायौ तत्र वाराहीं बिभ्रति तनुम्। नारसिंहेन्द्रसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सुराक्षेप क्षिप्तनक्षत्रसंहतिः। वज्रहस्ता तदैवैन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा चक्रस्तदैव सा। ततः परिवृतस्ताभिः ईशानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याः चण्डिकाम्। ततो देवी शरीरात्तो विनिष्क्रान्तादिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी। सा चाह धूम्रजटिलम् ईशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः। ब्रूहि शुम्भं निशुम्भं च दानवावधिगर्वितो ये चान्ये दानवा तत्र युद्धाय समुपस्थिताः। त्रैलोक्यमिन्द्रो लभतां देवा सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत। बलावलेपादतजेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवापि शितेन वः। यतो नियुक्तो दौत्येन तया देव्या शिवस्वयं शिवदूतीति लोकेऽस्मिन् ततः साख्यातिमागता। तेऽपि श्रुत्वा वजो देव्याः सर्वाख्यातं महासुराः अमर्षा पूरिता जग्मुः यत्र कात्यायनी स्थिता। ततः प्रथममेवाग्रे शरशक्तिवृष्टिभिः
ववर्षु युद्धदामर्षाः तान् देवीमरारयः साजतान् प्रहितान् बाणान् शूलशक्तिपरश्वतान् चिच्छेदलीलयाध्मात धनुर्मुक्तिर्महेषुभिः तस्याग्रतस्तदा काले शूलपादविदारितान् खट्वाङ्गपोदिदांश्चारीन् कुर्वती व्यजरत्तदा कमण्डलुजराक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रून् येन स्मधावति माहेश्वरी त्रिशूलेन तदा चक्रेण वैष्णवी दैत्यान् जघान कौमारी तदा शक्त्यादिकोपना ऐन्द्रियकुलिशपादेन शतशो दैत्यदानवाः पेदुर्विदारिदा पृथ्व्यां रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षतः वाराहमूर्त्या निपतन् चक्रेण च विदारिताः नहैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंहे च राजौ नादापूर्णदिगम्बरा चण्डाटहासैरसुराः शिवदूत्यभिदूषिताः पेदुपृथिव्यां पतितां स्तांशकादाधसा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वा विपायैर्विविधैः नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्या तत्प्रमाणस्तदासुरः युयुधे स गदापाणिः इन्द्रशक्त्या महासुरः ततश्चैन्द्रे स्ववज्रेण रक्तबीजमदाडयत कुलिशेन हतस्याशु बहुसुस्रावशोणितं समुत्तस्तुस्ततो योधाः तद्रूपा तत्पराक्रमाः यावन्तपतिदास्तस्य शरीराद्रक्तबिन्दवः तावन्तपुरुषा जाताः तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्र शस्त्रपादादिभीषणम् पुनश्च वज्रपादेन शतमस्य शिरो यदा ववाह रक्तं पुरुषाः ततो जाता सहस्रजः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रियम् असुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही च तदासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघः तेनासञ्छदशोऽसुराः तैश्चासुरासृक् सम्भूतैः असुरैः सकलं जगत् व्याप्तमासीत् ततो देव भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपादसम्भूतान् रक्तबिन्दोन्महासुरान् रक्तबिन्दो प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ति जरणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वा जघानाद गदया तत्र चण्डिका न चास्या वेदनां चक्रे गदापादोऽल्पिकामपि तस्या हदस्य देहात्तु बहुसुस्रावशोणितं यदस्तदस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता
येस्य रक्तपातान् महासुराः तांश्चगादाद चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः जघान रक्तबीजं तं चामुण्डा पीतशोणितं सपपादमहि पृष्ठे शस्त्रसङ्घर्षमाहतः निरक्तश्च महीपाल रक्तबीजो महासुरः तदस्ते हर्षमतुलम् अवापुस्त्रिदशा नृप तेषां मातृगणो जातो नर्ता शृङ्मदोद्धतः। ओम इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये रक्तबीजवतो नाम 8मोऽध्यायः।